राम सर्वेभ्यः. वेलकम टू भागवत भाव क्लास नंबर 21. गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे. न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो. जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट्, तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः. तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा, धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. Let us begin with the chanting of verse number 49. नैते गुणाः नैते गुणाः नैते गुणाः न गुणिनः न गुणिनः न गुणिनः महदादयो ये महदादयो ये महदादयो ये सर्वे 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 मनः प्रभृतयः मनः प्रभृतयः मनः प्रभृतयः सह देवमर्त्याः सह देवमर्त्याः सह देवमर्त्याः आद्यन्तवन्तः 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 उरुगाय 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 विदन्ति हि त्वाम् विदन्ति हि त्वाम् विदन्ति हि त्वाम् एवं विमृश्य एवं विमृश्य एवं विमृश्य सुधियः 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 विरमन्ति शब्दात् विरमन्ति शब्दात् विरमन्ति शब्दात् नैते गुणान गुणिनः नैते गुणान गुणिनः नैते गुणान गुणिनः नैते गुणान गुणिनः महदादयो ये महदादयो ये महदादयो ये सर्वे मनः प्रभृतयः सर्वे मनः प्रभृतयः सर्वे मनः प्रभृतयः सह देवमर्त्याः सह देवमर्त्याः सह देवमर्त्याः आद्यन्तवन्तः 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 उरुगाय विदन्ति हि त्वाम् उरुगाय विदन्ति हि त्वाम् उरुगाय विदन्ति हि त्वाम् एवं विमृश्य सुधियः एवं विमृश्य सुधियः एवं विमृश्य सुधियः विरमन्ति शब्दात् विरमन्ति शब्दात् विरमन्ति शब्दात् नैते गुणान गुणिनो महदादयो ये नैते गुणान गुणिनो महदादयो ये नैते गुणान गुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः सर्वे मनः प्रभृतयः सह देवमर्त्याः सर्वे मनः प्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हि त्वाम् आद्यन्तवन्त उरुगाय विदन्ति हि त्वाम् आद्यन्तवन्त उरुगाय विदन्ति हि त्वाम् एवं विमृश्य सुधियो विरमन्ति शब्दात् एवं विमृश्य सुधियो विरमन्ति शब्दात्
एवं विमृश्य सुधियो विरमन्ति शब्दात् नैते गुणा न गुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हि त्वाम् एवं विमृश्य सुधियो विरमन्ति शब्दात् Good. तत्ते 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 अर्हत्तम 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 नमस्तुति कर्म पूजाः नमस्तुति कर्म पूजाः नमस्तुति कर्म पूजाः नमस्तुति कर्म पूजाः कर्म स्मृतिः कर्म स्मृतिः कर्म स्मृतिः चरणयोः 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 श्रवणं कथायाम् श्रवणं कथायां श्रवणं कथायां संसेवया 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 त्वयि विना विनेति त्वयि विनेति त्वयि विनेति षडङ्गया किम् षडङ्गया किं षडङ्गया किं भक्तिञ्जनः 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 परमहंसगतौ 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 लभेत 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 तत्तेऽर्हत्तम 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 नमस्तुति कर्म पूजाः नमस्तुति कर्म पूजाः नमस्तुति कर्म पूजाः कर्म स्मृतिश्चरणयोः कर्म स्मृतिश्चरणयोः कर्म स्मृतिश्चरणयोः श्रवणं कथायाम् श्रवणं कथायां श्रवणं कथायां संसेवया त्वयि विना संसेवया त्वयि विना संसेवया त्वयि विना इति षडङ्गया किम् इति षडङ्गया किम् इति षडङ्गया किम् भक्तिञ्जनः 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 परमहंसगतौ लभेत परमहंसगतौ लभेत परमहंसगतौ लभेत तत्तेऽर्हत्तमनमस्तुति कर्म पूजाः तत्तेऽर्हत्तमनमस्तुति कर्म पूजाः तत्तेऽर्हत्तमनमस्तुति कर्म पूजाः कर्म स्मृतिश्चरणयोः कर्म स्मृतिश्चरणयोः कर्म स्मृतिश्चरणयोः कर्म स्मृतिश्चरणयोः श्रवणं कथायाम् कर्म स्मृतिश्चरणयोः श्रवणं कथायां कर्म स्मृतिश्चरणयोः श्रवणं कथायां संसेवया त्वयि विनेति षडङ्गया किम् संसेवया त्वयि विनेति षडङ्गया किम् संसेवया त्वयि विनेति षडङ्गया किम् भक्तिञ्जनः परमहंसगतौ लभेत भक्तिञ्जनः परमहंसगतौ लभेत भक्तिञ्जनः परमहंसगतौ लभेत तत्तेऽर्हत्तमनमस्तुति कर्म पूजाः
कर्म स्मृतिश्चरणयोः श्रवणं कथायां संसेवया त्वयि विनेति षडङ्गया किम् भक्तिं जनः परमहंसगतौ लभेत. Good. So that completes the Prahlada Stuti. This is the final verse of Prahlada Stuti.